ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तनपुंसकलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे सर्वादौ तावत् हकारान्तेषु तत्र स्वनडुः इति शब्दः तस्य रूपाणि साधितानि। तत्र शोभनाः अनड्वाहः यस्य कुलस्य इत्येवं विग्रहे स्वनडुः इत्येतस्मात् शब्दात् सुप्रत्यये परतः स्वमोर्नपुंसकात् इत्यनेन सूत्रेण सु इत्यस्य लुक् भवति। सम्यक्। अपि च तत्र दत्त्वम् अर्थात् वसुस्रंसु ध्वंसनुडहान्तः इत्यनेन दत्त्वं भवति। स्वनडुत् इति रूपं सिद्धं भवति। प्रकृते विशेषः एषः दृष्टः यत् हल्यादिसूत्रं प्रबाध्य स्वमोर्नपुंसकात् इत्यनेन सूत्रेण तत्र लुक् प्रवर्तते। एवं किल। अतः लुकि सति परतः प्रत्ययलक्षणाभावात् लुमताङ्गस्य इति नियमात् इति निषेधात् तत्र आमादयः न प्रवर्तन्ते। अर्थात् चतुर्नडोः रामदात्तः अंसम्बुद्धौ सामनडुहः इत्यादयः यथा यथं स्वस्वस्थाने न प्रवर्तन्ते इति भावः। अतः स्वनडुत् इति तदेव चर्त्वविकल्पेन रूपद्वयम् अत्र अस्माभिः दृष्टं। द्विवचने स्वनडुही इति रूपं तत्र दृष्टं। ततश्च चतुर्नडुः रामदात्तः इत्यनेन तत्र आमागमे सति अनड्वाङ्हि इति रूपं साधितम् इति बहुवचने। यतोहि अत्र तु लोपप्रसङ्गः नास्ति, लुक् प्रसङ्गः नास्ति। प्रकृते तु आमागमः भवितुम् अर्हत्येव। अतः स्वनड्वाङ्हि इत्यादीनि रूपाणि साधितानि। पुनस्तद्वत् नाम द्वितीयायामपि एवमेव रूपं सम्बोधने अपि च एवमेव रूपाणि भवन्ति। ततः तृतीया विभक्तितः आरभ्य पुल्लिङ्गे यथा रूपाणि आसन् तथैव रूपाणि भवन्ति इति अस्माभिः तत्र पठितं। शेषं पुंवत् इति कृत्वा इति हकारान्तेषु कश्चन विचारः विहितः। नूतनं सूत्रं तु किमपि अत्र न पठितं। तदनन्तरं तत्र वकारान्तान् शब्दान् आदाय कश्चन विमर्शः आरब्धः अस्ति। तत्र विमलदिव् इति शब्दः वकारान्ततया स्वीकृतः। तत्र विमलाः दिवः विमलाद्युः नैव विमलाद्यौः अर्थात् आकाशं यस्य दिवसस्य सः दिवसः अथवा नैव यस्य अह्नः, यतोहि विशेषणमत्र नपुंसकलिङ्गत्वेन एव स्वीकर्तव्यं। तच्च मूले स्वीकृतमेव अस्ति। यतोहि
विशेषणमिति न विशेष्यं। कुतः? यतोहि वयं हलन्तनपुंसकलिङ्गमिदं प्रकृते पठन्तः स्मः, अतः। सम्यक्। आम्, तर्हि तत्र उक्तं यत् मूले किं दिव उत् इति सुप्रत्ययः परतः भवति, तस्य हल्ङ्यादिना लोपः भवति। हल्ङ्यादिना इति न, सोमोर्नपुंसकादित्यनेन लुक् भवति। ततः दिव उत् इत्यनेन सूत्रेण वकारस्य स्थाने उकारः भवति, यणं भवति, विमलद्यु इति रूपं तत्र सिद्धं भवति। एवं किल? ततः अग्रे अत्र विशिष्टः कश्चन विचारः अस्माभिः आरब्धः वर्तते। सः सिद्धान्तः नाम प्रकृते यः पक्षः अस्ति, पूर्वपक्षः अस्ति, तं पूर्वपक्षं सकृत् श्रुत्वा पुनः तस्य समाधानं प्रति वयं गमिष्यामः। यतोहि पूर्वपक्षः तत्र मूले यथा उक्तः, तत्र व्याख्यात्रा च सरलतया यः उच्यमानः वर्तते, उक्तः च व्याख्यात्रा अपि, तं सरलतया वयं बुद्धौ आदौ स्थापयामः। ततः परमेव अत्र अग्रिमः विषयः स्पष्टः स्यात्। इति चेत् तत्र विमलदिव इत्यस्मात् शब्दात् औ प्रत्यये परतः विमलदिवी इति रूपं साधनीयम् अस्ति। जसि च परतः विमलदिवि इति च रूपं साधनीयं वर्तते। नैव, विमलदिवी इति रूपम् आम्, ततः परम् एकम् अन्यदपि रूपं विमलदिवि इति। एवं प्रायः तद् जसि परतः एव अस्ति, शसि परतः, यतोहि द्वितीयायाः अत्र विषये चर्च्यते अधुना विषयः। प्रथमा अपि द्वितीया अपि, एवं किल? तर्हि तत्र द्विवचने विमलदिवी इति रूपं भवति। तत्र तदेव उक्तं, नाम प्रकृते उत्वं स्यात्, नाम विमलदिवि इत्यवस्थायामेव तत्र वकारः यः वर्तते, नाम निष्पन्नं यत् पदं वर्तते, तस्मिन् यः वकारः अस्ति तत्र दिव उत् इत्यनेन उत्वं भवेत्। कुतः? तत्र समासे यः सुप् लुप्तः तं सुपम् आश्रित्य, एवं किल? विमलाद्यौः यस्य, विमल सु दिव सु, तत्र तं सुप्रत्ययम् आश्रित्य तत्र पदत्वं विमलदिव इति, तत्र विमलदिवी इत्यत्र विमलदिव इत्यस्यापि स्वीकृत्य वकारस्य स्थाने तत्र उत्वं स्यात्। तत्तु अनिष्टं किल? विमलदिवि इति रूपं नैव लप्स्यते तेन। तत्र तदेव प्रत्ययलोपे प्रत्ययलक्षणमिति, प्रत्ययलक्षणत्वं समाश्रित्य तत्र उत्वं स्यात्, पदान्तत्वं लभ्येत, यच्च दिव उत् इत्यस्य कृते अपेक्षितमेव भवति। अतः अनिष्टं रूपं स्यात् इति अस्माभिः गतपाठे एतावान् पक्षः दृष्टः। नाम व्याख्यातुः अनुसारं तत्र पठितः। यद्यपि मूले अयं विषयः वक्तव्यः अस्ति, अन्तर्वर्तिनीं विभक्तिमाश्रित्य पूर्वपदस्य इव उत्तरखण्डस्यापि पदसंज्ञायां प्राप्तायाम् इति मूले वक्ष्यते। तस्य एव विचारः अस्माभिः तत्र व्याख्यायां, नाम तस्य एव पूर्वपक्षत्वेन अस्माभिः विचारः क्रमशः व्याख्यायां पठितः, एवं किल? ततश्च तत्र केचन पूर्वपक्षाः अपि तत्र आगताः, नाम प्रकृते
सुबोधातुप्रातिपदिकयोः इति लुक् वर्तते खलु, अतः प्रकृते तु प्रत्ययलक्षणत्वं न भवति खलु इति चेत् तत्र उक्तं यत् न च लुकालुप्तत्वात् न प्रत्ययलक्षणमिति वाच्यम्, एवं खलु। तत्र इमाः एव च पङ्क्तयः गतपाठस्य अन्ते व्याख्यायाः लक्षिताः। पुनः पठन्नस्मि। न च लुकालुप्तत्वात् न प्रत्ययलक्षणम् इति वाच्यं। कुतः? पदसंज्ञायाः सुबन्तधर्मतया अङ्गधर्मत्वाभावेन तत्र नलुमताङ्गस्य इति निषेधः प्रवृत्तेः। नाम पदसंज्ञा खलु अपेक्षिता वर्तते दिव उत् इत्यस्य कृते। नाम तेन अङ्गकार्यं तु किमपि न कर्तव्यम् अस्ति, तेन तु पदं निमित्तीकृत्य तत्र कार्यं कर्तव्यं वर्तते, एवं खलु। अतः पदसंज्ञायाः सुबन्तधर्मत्वं भवति, न तु अङ्गधर्मत्वं भवति। अङ्गकार्यार्थं तत्र नलुमताङ्गस्य इत्यनेन प्रत्ययलक्षणस्य निषेधः क्रियेत। पदकार्यार्थं तु तत्र प्रत्ययलक्षणम् इत्यस्य निषेधः नाम नलुमताङ्गस्य इति निषेधः तत्र न प्रवर्तते। अतः तस्य प्रत्ययलक्षणत्वेन तत्र सुप्रत्ययः लभ्यते एव। अतः पदान्तत्वमपि लभ्यते एव। पदान्तत्वे सति तत्र वकारस्य उत्वं स्यात् इति उच्यते। तदेव अग्रे उक्तम्। अन्यथा राज्ञः पुरुषः राजपुरुष इत्यादौ पूर्वभागे नलोपादिकं न स्यात्। तत्रापि पदकार्यमेव अस्ति, नलोपः प्रातिपदिकान्तस्य इति खलु उच्यते। अतः तत्रापि तदेव पदसंज्ञायाः सुबन्तधर्मत्वम् अपेक्षितं वर्तते, न तु अङ्गधर्मत्वम्, एवं खलु। अतः तत्रापि नलुमताङ्गस्य इत्यस्य निषेधस्य प्रवृत्तिः न भवति, अपि तु लक्षणत्वेन तत्र सुप्रत्ययः परतः लभ्यते एव। अतः राजन् इत्यस्य पदत्वं मत्वा नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति, यतोहि तस्मै सूत्राय पदत्वम् अपि तस्य नान्तस्य अपेक्षितं भवति इति एवं रीत्या आशङ्क्य तत्र आशङ्काम् उक्तवान्। अन्तर्वर्तिनीम् इत्यादि इत्यतः अधुना श्रोतव्यं वर्तते अग्रे। मूले यथा पूर्वपक्षः उपस्थापितः तं पठित्वा पुनः वयम् अग्रे समाधानोन्मुखाः भविष्यामः इति अयं तत्र विषयः अस्माभिः गते पाठे पठितः। अस्माकं क्रमे हलन्तनपुंसकलिङ्गप्रकरणस्य अयं प्रथमः पाठः तत्र सम्पन्नः। अधुना तावत् हलन्तनपुंसकलिङ्गप्रकरणस्य द्वितीयः पाठः अस्माकं क्रमे आरब्धो भवति। आम्, तर्हि अग्रे कथयति नाम व्याख्याता किम् अन्तर्वर्तिनीम् इत्यादि उत्तरपदत्वे चेति न तत्र परिभाषा आरब्धा। नाम वस्तुतः मूले या पङ्क्तिः अन्तर्वर्तिनीं विभक्तिमाश्रित्य पूर्वपदस्य इव उत्तरखण्डस्यापि पदसंज्ञायां प्राप्तायाम् इति एतावताः पङ्क्त्याः एतावतः भागस्य अस्माभिः स्पष्टता कृता अस्ति व्याख्याने। नाम पूर्वपक्षः अस्ति, पङ्क्त्याः एतावति भागे पूर्वपक्षः वर्तते। नाम का समस्या, का अनिष्टता अत्र प्राप्यमाणा वर्तते इति विषयः तत्र वर्तते। सम्यक्। नाम पूर्वपदस्य इव, नाम यथा पूर्वपदस्यापि पदत्वम् अस्ति तद्वत् उत्तरखण्डस्यापि, नाम विमलदिव इत्यत्र विमलदिवि इत्यत्र पूर्वपदं किं विमल, उत्तरपदं किं दिव। तत्र पुंवदभावेन विमला इत्यस्य स्थाने विमल इति आगच्छति। तच्च अत्र व्याख्यात्रा न उक्तं, परन्तु मया स्मारितमासीत् गतपाठे अपि। तदेव विमलाद्यौहौ यस्य अह्नः इति खलु विग्रहः कृतः। तद् विमला इत्यस्य विमल इति तदेव स्त्रियाः पुंवदभाषितपुंसकादनोः समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इत्यनेन सूत्रेण तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते बहुव्रीहिप्रकरणे। बहुव्रीहाः अपि पुंवदभावसन्दर्भे। आम्, तर्हि प्रकृते विमल इत्यस्य अथवा विमला इति पुंवदभावं प्राप्तवान् अस्ति यः शब्दः विमल इति रूपेण,
तस्य यथा पदत्वं भवति तद्वत् उत्तरखण्डं नाम पूर्वपदस्य खण्डः यः वर्तते अथवा उत्तरपदं यद् वर्तते किं दिव इति तस्यापि प्रत्ययलक्षणत्वेन पदसंज्ञायां प्राप्तायां नाम पदसंज्ञा प्राप्ता वर्तते एवं खलु। अतः तस्याः पदसंज्ञायाः निषेधाय प्रकृते वार्तिकं पठ्यते। सम्यक् इदं वार्तिकम् अस्माभिः सावधानतया पठनीयं यतोहि अस्य वार्तिकस्य उत्तरोत्तरम् अग्रिमेषु प्रकरणेषु अस्माकं आवश्यकता भविष्यति। न इदं वार्तिकम् अस्माकं पुरतः आगमिष्यति तद्धितेषु वा भवतु एवं खलु तदुत्तरवर्ति प्रकरणेषु वा भवतु। अतः इदं वार्तिकम् अस्माभिः अत्र अवगन्तव्यम् अस्ति। एतस्य च अवगमनं पूर्णतया तदेव नाम एतावता अस्माभिः समस्यायाः अवगमनं यदि कृतं तर्हि अस्य वार्तिकस्य अवगमनमपि नूनमेव अत्र भविष्यति। सम्यक्। आं वार्तिकमस्ति उत्तरपदत्वे च अपदादिविधौ प्रतिषेधः। कः अर्थः वार्तिकस्य उत्तरपदत्वे इति सप्तम्यन्तं पदं भवति च इति अव्ययपदं भवति अपदादिविधौ इति सप्तम्यन्तं भवति प्रतिषेधः इति प्रथमान्तं भवति। उत्तरं च पदं च उत्तरपदम् उत्तरपदस्य भावः उत्तरपदत्वं तस्मिन् उत्तरपदत्वे पदम् आदिः यस्य तत् पदादि न पदादि अपदादिनः विधिः अपदादिविधिः अथवा पुंलिङ्गे अपि कर्तुं शक्यते। नाम नाम पदस्य आदिः पदादिः न पदादिः अपदादिः अपदादिश्चैषः विधिः च अपदादिविधिः एवमपि विग्रहः कर्तुं शक्यते। इतोपि स्फुटता उदाहरणेषु भविष्यति अथवा व्याख्यातारं पश्यामः सः कथयिष्यति। पश्यामः कथयति समासे उत्तरखण्डस्य पदसंज्ञायां कर्तव्यायाम् एवं खलु। समासः अस्ति क्वचित् तत्र उत्तरपदं यद् वर्तते अथवा उत्तरखण्डं यद् वर्तते उत्तरखण्डः नाम उत्तरभागः यतोहि पूर्वभागः उत्तरभागः एवं रीत्या भागद्वयं सामान्यतया समासे भवति खलु। यथा विमलदिव इत्यत्र विमल इति पूर्वपदं दिव इति उत्तरपदम् अथवा विमल इति पूर्वखण्डः दिव इति उत्तरखण्डः एवं खलु कथयति। समासे उत्तरखण्डस्य नाम उत्तरखण्डत्वेन विद्यमानः यः दिवशब्दः अत्र उदाहरणाय कथयति उत्तरखण्डस्य पदसंज्ञायां कर्तव्यायाम् अन्तर्वर्तिविभक्तिलोपे एवं किल। नाम तत्र यथा विमला सु दिव सु इत्यत्र सु इत्यनयोः तत्र लोपः क्रियते। सुबोधः तु प्रातिपदिकविधिना लुक् क्रियते। सम्यक् कथयति प्रत्ययलक्षणप्रतिषेधो वक्तव्यः नाम प्रत्ययलक्षणस्य प्रतिषेधः कथनीयः परन्तु पदादिविधिं वर्जयित्वा इत्यर्थः। नाम यदि तत्र पदादिविधिः कश्चन क्रियमाणः वर्तते नाम उत्तरपदत्वेन यः विराजते तस्य पदस्य आरम्भे कश्चन वर्णः तस्य कश्चन विधिः विधानं यदि कर्तव्यं भवति तदा अयं निषेधः न प्रवर्तते। नाम उत्तरपदत्वे प्रत्ययलक्षणस्य प्रतिषेधः यः उच्यमानः वर्तते सः पदादिविधिं वर्जयित्वा एव भवति। अपदादिविधौ अयं प्रत्ययलक्षणप्रतिषेधः न प्रवर्तते तत्तु अनुपदमेव वक्ष्यते। नाम अपदादिविधौ इत्यस्य वक्तव्यस्य प्रयोजनं किम् इति एवं खलु कथयति अग्रे वार्तिकमेतत् नाम इदं वार्तिकम् अस्ति। वार्तिकं च किं भवति इति वयं जानीमः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहुः वार्तिकज्ञाः विचक्षणाः इति। सम्यक्
आं तर्हि तत्र कथयति मूले उक्तं खलु इति प्रत्ययलक्षणं एतेन वार्तिकेन प्रकृते प्रत्ययलक्षणं न भवति। नाम विमलदिवि इत्यत्र यः दिव् इति उत्तरखण्डत्वेन विराजते शब्दः सः सुप्रत्ययं लुप्तं समाश्रित्य तत्र पदत्वं न प्राप्नोति। कुतः? प्रत्ययलक्षणस्य एव तत्र अभावात्। सम्यक्। अतः तत्र यः नाम विमलदिव् इत्यत्र विद्यमानः यः वकारः वर्तते तस्य पदत्वाभावे अथवा पदान्तत्वाभावे दिव उत् इत्यनेन पदान्तत्वाभावे इत्येव वक्तव्यं दिव उत् इत्यनेन उत्तमपि न भवति इति भावः। यतोहि प्रत्ययलक्षणप्रयोजनस्य फलं किं? पदत्वाभावसम्पादनं। पदत्वाभावसम्पादनं कुतः? दिव उत् इत्यस्य अत्र अप्रवृत्तिः, नाम प्रवृत्तिः न भवतु इति। सम्यक्। कथयति औङि रूपम् इति। औ इति प्रत्यये परतः इदं रूपं भवति इति भावः। अतः विमलद्यु विमलदिवी इति रूपं। औङ् इत्यस्य स्थाने शी इति आदेशः इति अस्माभिः पूर्वमेव श्रुतं खलु। अतः विमलदिवी इति रूपं भवति। सम्यक्। ततः प्रकृते किमुच्यते इति चेत् आम् अन्यदपि एकं रूपं मूले प्रदत्तं वर्तते खलु। तत्र विमलदिवि व्याख्याता कथयति शसि सति जशसोः शिः इति शिभावे रूपसिद्धिः इति अझलन्तत्वान्ननुम् इति कथयति। तर्हि शसि इत्येव कुतः सङ्कीर्तनं कृतं? जसि न भवति वा न वा? जसि इदं रूपं न स्याद् वा? भिन्नं रूपं स्याद् वा? तथा न स्यात्। विमलदिवि इति सिद्धम्। आं सत्यं, जसि अपि इदमेव रूपं। विमलदिव जस् इत्यवस्थायां जशसोः शि इत्यनेन जसः स्थाने शि इति भवति। विमलदिव इ विमलदिवि इति रूपं सिद्धं भवति। द्वितीया बहुवचने अपि इदमेव रूपं भवति। अतः प्रथमाविभक्तौ द्वितीयाविभक्तौ च समानं रूपं। सम्यक्। सम्बोधने अपि एवं किल। तर्हि विमलद्यु विमलदिवि विमलदिवि इत्येवं रीत्या प्रथमाविभक्तिः द्वितीयाविभक्तिः च अत्र सिद्धा भवति इति भावः। सम्यक्। इति वार्तिकस्य प्रयोजनम् अत्र पठितम्। आपदादौ इति तत्र कुतः उक्तम् इत्यस्य प्रयोजनमपि अत्रैव स्फुटीक्रियमाणं वर्तते। यतोहि अग्रिमप्रकरणेषु अस्य अपेक्षा भविष्यति। अतः वार्तिकेन क्रियमाणस्य कार्यस्य कश्चन निषेधः अपि अत्र एव वर्तते। सम्यक्। कः? अपदादिविधौ इति। तर्हि किमुक्तवान् अन्ते? अधुना अझलन्तत्वान् ननु, नाम झलन्तत्वं नास्ति अतः नु न भवति वा न वा? व इति वर्णः झल् प्रत्याहारे क्व आगच्छति? नागच्छति खलु। अतः तत्र विमलदिव इत्यस्मात् परतः जसि वा शसि वा तत्र नपुंसकस्य झलचः इत्यनेन नुमागमः वक्तुं न शक्यः। अजन्तत्वमपि नास्ति, झलन्तत्वमपि नास्ति। अतः झलन्तत्वाभावात् प्रकृते नुमागमः अपि नैव शङ्कनीयः इति भावः। समीचीनं। ततः तत्र एवम् अग्रे कथयति।
दधिसेचौ इति नाम मूले आरब्धवान् खलु, प्रत्युदाहरणोपस्थापितवान् खलु। अपदादिविधौ किं नाम अपदादिविधौ इति कुतः उच्यते तर्हि निश्चयेन तत्र तादृशम् उदाहरणं किमपि देयं यत्र पदादिविधिः कश्चन जायमानः स्यात् प्रत्ययलक्षणम् आश्रित्य। तत्र च उत्तरपदे च आपदादिविधौ इत्यत्र अपदादिविधौ इति ग्रहणसामर्थ्यात् प्रत्ययलक्षणस्य निषेधस्य अप्रवृत्तिः नाम प्रत्ययलक्षणं तत्र प्रवर्तते एव इति च अस्माभिः प्रतिपादनीयमस्ति। सम्यक् कथयति। तत्र उदाहरणं प्रदीयते। दधिसेचौ इत्यस्ति उदाहरणं। कथयति तत्र नाम कथम् अयं नाम अत्र कः शब्दः वर्तते, कथं दधिसेचौ इति पदं सिद्धं भवति इति कथयन्नस्ति। कथयति सिञ्चतेः क्विप् एवं किल, सिञ्च इति धातुः तस्मात् क्विप् प्रत्ययः भवति दधि उपपदे सति। दध्नः सेचौ दधिसेचौ एवं किल, प्रथमाविभक्तेः द्विवचने इदं रूपम् एवं किल। कथयति समासे पूर्वोत्तरपदावयव सुपोर्लुकि एवं खलु। नाम दध्नः सेचौ दधिसेचौ, कथमत्र विग्रहः कथं दधि ङस् सेच औ एवं किल। कथयति पदावयव सुपोः लुकि नाम सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् खलु भवति। कथयति समासात् पुनः सूत्पत्तिरिति स्थितिः नाम दधि सेच् इति शब्दः सिद्धः भवति, तस्मात् सूत्पत्तिः भवति। वस्तुतः दधिसेच् इति एव साधनीयः आदौ, तस्मात् सुबुत्पत्तिः नाम प्रथमाविभक्तेः द्विवचनविवक्षायाम् औ इति प्रत्ययः तत्र विधेयः एवं खलु। आदौ दध्नः सेक् दधि सेच् इति शब्दः साधनीयः नाम दधि ङस् सेच औ सेच सु इत्यवस्थायां नाम विग्रहवेलायाम् एकवचनान्ततयापि विग्रहः स्वीकर्तुं शक्यः। ततः द्विवचनविवक्षायां तत्र द्विवचनप्रत्ययस्य वयं विधानम् उपस्थापयितुं शक्नुमः निष्पन्नात् दधिसेच इत्यस्मात् शब्दात् एवं किल। तर्हि तत्र उक्तं समासे पूर्वोत्तरपदावयव सुपोर्लुकि समासात् पुनः सूत्पत्तिरिति स्थितिः। सम्यक् अस्तु। नाम दधिसेच् औ इति सूत्पत्तिः जायते। कथयति तत्र उत्तरखण्डात् उत्तरां विभक्तिं लुप्तां नाम सेच इत्यस्मात् अस्माभिः सुप्रत्ययः एवं किल लोपितः खलु। सापि विभक्तिः नाम सः प्रत्ययः अपि विभक्तिरेव। कथयति उत्तरां विभक्तिं लुप्तां प्रत्ययलक्षणेन आश्रित्य नाम प्रत्ययलक्षणत्वेन तत्र सा विभक्तिः तत्र आश्रिता भवति। कथयति सेच् इत्यस्य पदत्वेन, सेच् इत्यस्य पदत्वमस्ति अधुना। कथयति तत्सकारस्य पदादितया नाम तत्र सकारः यः वर्तते सः पदस्य आदौ लभ्यते। सात्पदाद्योः इति षत्वनिषेधः इष्टः। सम्यक्। नाम सात्पदाद्योः इत्यनेन सूत्रेण तत्र षकारस्य निषेधः इष्यते एवं खलु। अत एव दधिसेचौ इति भवति, अन्यथा दधिषेचौ इति अनिष्टं रूपं स्यात् एवं खलु। कथयति नाम तदेव वस्तुतः इदमेव प्रयोजनं सिद्धं नाम प्रकृते पदस्य आदौ विद्यमानस्य सकारस्य सात्पदाद्योः इत्यनेन सूत्रेण षत्वं न भवतु, तदर्थं प्रकृते सेच् इत्यस्य पदत्वमेव न भवतु।
पदत्वञ्च तदा न भविष्यति यदा प्रत्ययलोपे प्रत्ययलक्षणत्वेन अन्तर्वर्तिनी विभक्तिः अत्र नैव लप्स्यते वा न वा? तदा खलु पदत्वापायः। तदर्थञ्च प्रकृते तत्र अपदादिविधौ इति नैव पदत्वम् अपेक्षितं। सम्यक्। चेत् सेच् इत्यस्य पदत्वम् अपेक्षितं। तच्च तदैव भविष्यति यदा तत्र प्रत्ययलोपे प्रत्ययलक्षणस्य निषेधस्य बाधः भविष्यति। प्रत्ययलक्षणस्य निषेधः कः? प्रत्ययलक्षणस्य निषेधः अधुनैव अस्माभिः पठितः खलु, उत्तरपदत्वे चापदादिविधौ प्रतिषेधः। तत्र प्रत्ययलक्षणस्य निषेधस्यापि निषेधः कः? अपदादिविधौ इति निषेधस्य निषेधः। नाम अयं प्रतिषेधः अथवा अयं निषेधः अपदादिविधौ, नाम पदादिविधौ न प्रवर्तते इति भावः। तर्हि पदादिविधिः प्रकृते सात्पदाद्योः इति षत्वं वर्तते, यच्च पदादेः षत्वनिषेधः वर्तते। यश्च पदादेः पदस्य आदौ विद्यमानस्य सकारस्य निषेधं, सकारस्य षत्वस्य निषेधं कथयति। एतदर्थं भवद्भिः आदौ सम्यक्तया सात्पदाद्योः इत्यस्य सूत्रार्थः बुद्धौ स्थापनीयः स्यात्। सम्यक् सरलः एव अस्ति। सात् इति यः प्रत्ययः वर्तते तस्य सकारस्य पदादौ यः विद्यमानः यः सकारः तस्य च षत्वस्य निषेधः तेन उच्यते। अग्रे सूत्रमिदं पठिष्यते। सम्यक् कथयति। षत्वनिषेधः इष्टः। कथयति उत्तरपदत्वे प्रत्ययलक्षणप्रतिषेधः। नाम एवं रीत्या वार्तिकं कथयामः। तत्र अपदादिविधौ इति दलनिवेशं न कुर्याम, अथवा इति पदं तत्र न निवेशयामः। कथयति इत्येतावति एव उक्ते, एतावति एव अत्र वचने कृते कथयति उक्ते तु सेच् इति उत्तरखण्डस्य पदसंज्ञायां कर्तव्यायां प्रत्ययलक्षणप्रतिषेधः स्यात्। केन? उत्तरपदत्वे प्रत्ययलक्षणप्रतिषेधः इत्यनेन एव। सम्यक् कथयति। तथा च सेच् इत्यस्य सुबन्धत्वाभावेन, नाम सुबन्धत्वं न लप्स्यते, सुबन्धत्वं नास्ति चेत् पदत्वम् अपि न लप्स्यते। अपदतया, नाम तस्य पदत्वं नास्ति, पदत्वं नास्ति चेत् तदेव कथयति तत्सकारस्य पदादित्वाभावेन, नाम सः पदस्य आदौ अपि तस्य विद्यमानः सकारः न लभ्येत। यदि पदमेव नास्ति तर्हि पदस्य आदौ सः सकारः अस्ति कथं वा वक्तुं शक्यते? षत्वनिषेधः न स्यात्, षत्वस्य निषेधः अपि तत्र न प्रवर्तेत इत्युच्यते। कथयति अतः अपदादिविधौ इत्युक्तम्। अतः तत्र अपदादिविधौ इति दलनिवेशः कृतः इति भावः। कथयति षत्वनिषेधस्य पदादिविधितया, नाम षत्वनिषेधः सात्पदाद्योः इति यद् वर्तते तस्मै पदादिः अपेक्षितः, कश्चन पदादिः अपेक्षितः सकारः, अत एव सः पदादिविधिः वर्तते। पदादिविधितया तस्मिन् कर्तव्ये प्रत्ययलक्षणमाश्रित्य, प्रत्ययलक्षणं समाश्रित्य सेच् इत्यस्य पदत्वात्, एवं किल, तत्सकारस्य सात्पदाद्योः इति षत्वनिषेधः निर्बाधः। नाम षत्वनिषेधः तत्र भवत्येव, तत्र क्लेशः एव नास्ति, क्लेशः एव न भवति इति। अपदादिविधौ इति दलनिवेशकारणात् इदं सम्पन्नं भवति सर्वमपि इति भावः। सम्यक् इति एकः कश्चन विचारः अत्र कृतः। अधुना अत्रैव अपरः अपि कश्चन विचारः अस्ति। एवं किल? वस्तुतः एतावता अस्माभिः यत् दलप्रयोजनं श्रुतं तद् मूले पङ्क्तिः पठिता अस्ति खलु, इह षत्वनिषेधे कर्तव्ये पदत्वम् अस्त्येव
इत्यस्य व्याख्यानम् अस्माभिः तावता कृतम् अस्ति तावदेव नाम षत्वनिषेधे कर्तव्ये पदत्वम् अस्ति वा कुतः अपदादिविधौ इति वचनसामर्थ्यात् अथवा इति निषेधस्यापि निषेधसामर्थ्यात् सम्यक् अग्रे कथयति ननु सेच् इत्युत्तरखण्डस्य पदत्वीये चकारस्य कुत्वं स्यात् एवं खलु नाम प्रकृते अपदादिविधिः इत्युच्यते तत्र नाम अपदादिविधौ तत्र प्रत्ययलक्षणस्य निषेधः न वक्तव्यः इति खलु उक्तं तर्हि अत्र सेच् यः वर्तते सः सेच् पदम् अस्माभिः सम्पादितं किल प्रत्ययलक्षणत्वम् आश्रित्य अत एव तत्र सार्वदाद्योः इत्यस्य प्रवृत्तिः खलु प्रवृत्तिः खलु जाता सः निषेधः अत एव तत्र सम्भवः खलु तस्य निषेधस्य अत एव सम्भवः खलु तत्र इति चेत् पदत्वं सेच् इत्यस्य अस्ति यदि तर्हि कथयति सेच् इति उत्तरखण्डस्य पदत्वे चकारस्य कुत्वं स्यात् नाम चोह्कुः इति अपि पदत्वमाश्रित्य प्रवर्तते खलु तस्मै अपि पदान्तत्वं खलु अपेक्षितं वर्तते सेच् इत्यस्य पदत्वमस्ति इति च उक्तमेव सम्यक् कथयति तर्हि प्रकृते चोह्कुः इत्यनेन कुत्वं स्यात् इति कथयति चकारस्य कुत्वे तुनेति इति नाम चकारस्य कुत्वे तु पदत्वं नास्ति इति अन्वयः तदेव कथयति व्याख्याता कुत्वे कर्तव्ये तु सेच् इत्यस्य पदत्वं नास्त्येव कुतः तदेव कथयति कुत्वस्य पदान्तविधित्वेन नाम एषः विधिः पदान्तविधिः अस्ति भोः पदादिविधिः नास्ति सात्पदाद्योः इतिवत् पदादिविधिः नास्ति पदान्तविधिः अस्ति एषः कथयति पदान्तविधित्वेन पदादिविधिभिन्नतया तस्मिन् कर्तव्ये प्रत्ययलक्षणप्रतिषेधसत्त्वेन तत्र तु प्रत्ययलक्षणस्य प्रतिषेधः भविष्यत्येव एवं किल पदत्वाभावादिति भावः नाम पदत्वस्य तत्र अभावः भवति इति कारणात् सम्यक् अतः कुत्वसन्दर्भे अपदादिविधौ इति निषेधः नैव शङ्क्यः यतोहि तत्र पदादिविधिरेव नास्ति तत्र तु पदान्तविधिः वर्तते अतः पदान्तविधौ कर्तव्ये तत्र लक्षणप्रतिषेधः प्रवर्तते एव अतः पदत्वाभावात् पदान्ते चकारस्य स्थितेः अभावात् च चोह्कुः इति कुत्वं नैव अत्र शङ्कनीयम् इति भावः सम्यक् तत्र मूले तु तावत् विचारः उपसंहृतः वकारान्ताः शब्दाः अपि नाम वकारान्तं शब्दमादाय अपि विचारः उपसंहृतः दृश्यते परन्तु प्रकृते ग्रन्थकारः नैव व्याख्याकारः तत्र उदग्रन्थस्थान् कांश्चन विचारान् उपस्थापयन्नस्ति तान् विचारान् वयं यथाशक्ति अवगन्तुं यत्नं कुर्मः अथवा तत्र अवगन्तुं यत्नं कुर्मः अथवा सामान्यतया शृणुमः तावदेव आम् के सन्ति ते विचाराः एकवारं पठामः कथयति ननु दधि सिञ्चते इति सिञ्चते वा सिञ्चति वा इति स्यात् वा द्रष्टव्यं नाम अत्र आत्मनेपदत्वमपि स्यात् वा इति अस्तु ननु दधि सिञ्चत इति सोपदात् विचि एवं खलु आं नाम दधि उपपदे सति सिञ्च इति धातोः विच् प्रत्ययः भवति कथयति उपपदसमासे नाम दधि सिच् तत्र गुणः च भवति दधि सेच् इति खलु नाम एवं रीत्या खलु शब्दः साधितः एषः कः दधि सेच् इति कथयति उपपदसमासे नाम उपपदसमासः क्रियते एवं किल षत्वं दुर्वारं नाम षत्वस्य अत्र प्रवृत्तिः स्यादेव
एवं खलु कथं कथयति गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राग् सुबुत्पत्तेः इति अग्रे एका परिभाषा समासप्रकरणे आगमिष्यति। इदानीम् अत्रत्यः विचारः यदि अवगन्तव्यः तर्हि एषा या परिभाषा वर्तते का गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः अस्याः परिभाषायाः किञ्चित् सामान्यः परिचयः अस्माकम् अपेक्षितः वर्तते। अस्माभिः पूर्वम् उपपदसमासः नाश्रितः इति स्मरन्तु। पूर्वम् उपपदसमासः नाश्रितः। पूर्वं तु कथं दध्ना सेचौ दधिसेचौ इत्युक्तं वर्तते। प्रकृते तु दधि सिञ्चते इति एवं रीत्या एवं विग्रहं प्रदर्श्य तत्र उपपदसमासः आश्रितः वर्तते। दधि उपपदपूर्वकः सिञ्चधातोः क्विपि प्रत्यये तत्र नकारलोपः भवति, दधिसिच् इति अवशिष्यते, लघुपदगुणः भवति, दधिसेच् इति शब्दः सिद्धः भवति। अर्थभेदः वर्तते समासभेदकारणात्। तत्र तदेव कथयति गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः नाम गतिसंज्ञकः कारकं च यद् वर्तते उपपदं च यद् वर्तते एतेषां कृद्भिः सह समासवचनं यदि वक्तव्यं तर्हि तद् सुबुत्पत्तेः प्राक् भवति। नाम सुबुत्पत्तेः अनन्तरम् आदौ समासः वक्तव्यः। एवं खलु कथयति इति वक्ष्यमाणेन सेच् इत्यस्य अन्तर्वर्ति सुबभावेन नाम तत्र सुबुत्पत्तिरेव न जाता वर्तते। अतः अन्तर्वर्ति सुबपि तत्र कुतः न भवति एव खलु कथयति अपदान्ततया नाम पदान्तत्वं न लभ्यते कस्य सेच इत्यस्य पदान्तत्वं न लभ्यते इति कृत्वा सात्पदाद्योः इति निषेधस्य तत्र अप्रवृत्तेः नाम सात्पदाद्योः इत्यस्य निषेधस्य तत्र प्रवृत्तिरेव न स्यात्। एवं खलु अतः दधिषेचौ इत्येव रूपं तत्र स्यात्। अस्य विचारस्य अवगमनाय पुनः कथयन्नस्मि गतिकारकोपदानां कृद्भिः सह समासवचनम् इत्यस्य प्राक् संस्कारः कश्चन अपेक्षितः अर्थः सामान्यतया वा ज्ञातः स्यात्। यदि सद्यः अस्य अर्थः नाम मया सामान्यतया यः उक्तः तत्र ग्रहणे यदि कष्टम् अस्ति तर्हि भवन्तः समासप्रकरणेषु एतद्वार्तिकपठनवेलायां तत्र कर्तृकरणे कृता बहुलम् इत्यत्र इदं पठ्यते इति सूत्रपठनसमये इदं वार्तिकं पठ्यते। अतः तत्र गत्वा नाम एषः न्यायः तत्र पठ्यते। तत्र गत्वा भवन्तः फुट्नोट् स्थापयितुं शक्नुवन्ति। अस्य च पृष्ठस्य सङ्ख्यां तत्र लेखितुं शक्नुवन्ति। तां परिभाषाम् अवगत्य पुनः अत्रत्यं विचारं यदा भवन्तः द्रक्ष्यन्ति तदा अत्रत्यस्य विचारस्य अपि पूर्णतया स्पष्टता भविष्यति। सम्यक्। अयञ्च विचारः तत्र मया नाम एषा परिभाषा मम पूर्वम् अवगता वर्तते। अतः अत्रत्यं विचारम् अहं तु अवगच्छन् अस्मि। भवन्तः अपि पश्चात् अवगमिष्यन्ति अथवा अधुना वा यत्नेन अवगन्तुं शक्नुवन्ति। अस्तु कथयति सात्पदाद्योः इति निषेधस्य तत्र अप्रवृत्तेः इत्युक्तं नाम तस्य प्रवृत्तिः न भवति। कथयति इति चेत् अत्र कथयति अत्र सोपदात् सिचेः विचः अनभिधानम् इति भावः इति कैयटः। नाम प्रकृते सोपदात् सिच् धातोः विच् प्रत्ययः प्रवर्तेत इति एतादृशः प्रयोगः न दृश्यते। तत्र अनभिधानमेव भवति इति कैयटः समाहितवान्। नाम कैयटाचार्यः एवं तत्र अनभिधानत्वेन एव प्रकृते नाम निवृत्तिं करोति। नाम एतादृशः प्रयोगः एव न भवन्ति। अतः एतादृशी कल्पना एव न कर्तव्या। एवं रीत्या सः समाधानं कथयति पदात् आदिः पदादिः इति पक्षे तु एवं खलु एवं किल पदात् आदिः नाम पदात् परतः यः वर्तते आदिः तथा रीत्या यदि सात्पदाद्योः इत्यत्र विग्रहः स्वीक्रियेत कथयति उपपदसमासेपि षत्वं सुपरिहरं नाम उपपदसमासे सत्यपि षत्वं सुपरिहरं नाम षत्वस्य तत्र निवारणं कर्तुं शक्यते। परन्तु पदात् आदिः पदादिः इति विग्रहः अपदादिविधौ नाम तद् प्रत्ययलक्षणे
तत्र अधुनैव अत्र यद् वार्तिकं पठितं खलु उत्तरपदत्वे अपदादिविधौ प्रतिषेधः इत्येतस्मिन् विषये उच्यते वा? एवं किल? अथवा साधपदाद्योः इत्यत्र विद्यमानपदादिशब्दविषये उच्यते वा? प्रायः प्रत्ययलक्षणे उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इत्येतस्मिन् विषये उच्यते वा इति भाति। पश्यामः एकवारं। नाम पदात् आदिः पदादिः, नाम एवं रीत्या विग्रहः यदि कृतः, क्व आदौ अत्र वार्तिके एव पश्यामः अपदादिविधौ इत्यत्र। पदात् आदिः यः तत्र यदि विधिः जायमानः वर्तते तत्र न पदादिविधौ नाम तादृशपदादिविधौ प्रत्ययलक्षणस्य प्रतिषेधस्य निषेधः न प्रवर्तते। आम्, तथा यदि विग्रहः स्वीकृतः तर्हि प्रकृते तत्र उपपदं नाम दधि एतस्मात् परतः यत् पदं वर्तते तत्र प्रत्ययलक्षणत्वस्य निषेधः वक्तव्यः, पदत्वं सम्पद्यते, तस्मात् सात्पदाद्योः इत्यस्य प्रवृत्तिः भवति, अतः षत्वं सुपरिहरं नाम षत्वं तत्र परिहर्तुं शक्यते, तस्य निवारणं कर्तुं शक्यते इति भावः। सम्यक् कथयति। न चैवम् अपि परमश्चासौ दण्डी च परमदण्डी। नाम एवमपि नाम कुतः पदात् आदिः पदादिः एवं रीत्या विग्रहः यदि स्वीक्रियेत तर्हि कथयति परमश्चासौ दण्डी च परमदण्डी। सः प्रियः यस्य सः परमदण्डी प्रियः इत्यत्र अवान्तरतत्पुरुषस्य एवं खलु कर्मधारय तत्पुरुषगर्भबहुरिः अस्ति खलु अत्र, अतः कथयति अवान्तरतत्पुरुषस्य नाम परमदण्डी इत्यत्र यः तत्पुरुषः वर्तते कर्मधारयाख्यः उत्तरखण्डे नलोप अनुपपत्तिः। नाम उत्तरखण्डे नाम दण्डिन् इत्यत्र नकारस्य लोपः न स्यात्। कुतः कथयति उत्तरपदत्वे च इति प्रतिषेधेन नाम उत्तरपदत्वे चापदादिविधौ एवं खलु इति प्रतिषेधेन तस्य पदत्वाभावात् नाम तस्य पदत्वं न भवत्येव इति वाच्यं। नाम एवं न वक्तव्यं। कुतः कथयति मध्यपदत्व अनाक्रान्तस्य एव उत्तरखण्डस्य विवक्षितत्वादित्यास्तां तावत्। नाम प्रकृते मध्यपदत्वं प्राप्तवान् वर्तते, मध्यपदत्वं प्राप्तवत् वर्तते यत् पदम्, अथवा मध्यपदत्वेन अनाक्रान्तं वर्तते यत् पदं तादृशमेव पदमत्र विवक्षितं। नाम प्रकृते उत्तरपदत्वेन तादृशम् उत्तरपदं नापेक्षितं यत् समासान्तरे प्रविश्य क्वचित् मध्यपदत्वं प्राप्नोति। यतः परमदण्डिप्रियः इत्यत्र दण्डिन् इति पदं मध्यपदत्वमपि भजते, अतः तत्र अयं नियमः अयं निषेधः न प्रवर्तते। एतादृशविचारस्य चर्चा अग्रेपि भविष्यति, अतः अत्रापि ईषद्बुद्धिं कुर्मः यदि अग्रे काचित् सरलता भविष्यति। सम्यक् कथितवान् इत्यास्तां तावत्, नाम अलम् एतावता विचारेण अत्र इति कथयति। इति वान्ताः नाम एवञ्च वकारान्ताः शब्दाः अपि अत्र सम्पन्नाः भवन्ति। मूलेपि उक्तम् इति वान्ताः इति। सम्यक् एवं तर्हि अतीव मुख्यः विषयः अत्र अस्माभिः तत्र उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति प्रत्ययलक्षणप्रतिषेधविषये पठितः। तत्रैव अवान्तरप्रतिषेधः नाम निषेधस्यापि निषेधः अपदादिविधौ इति वचनेन पठितः। तत्र सूक्ष्माः विचाराः अस्माभिः कृताः, तेषां च आवश्यकता न केवलम् अत्रैव परन्तु अनुपदम् अग्रेपि भविष्यत्येव। अतः पुनः पुनः वा अत्र चिन्तनेन अयं विषयः अस्माभिः मूले उक्तः विषयः स्पष्टः कर्तव्यः। सम्यक् अस्तु। ततः अग्रे उच्यते अथ रेफान्ताः निरूप्यन्ते इति। व्याख्याता कथयति
रेफान्ताः अथवा रकारान्ताः शब्दाः अधुना निरूप्यन्ते इति भावः। मूले तु तत्र वाह वारी इति उक्तं खलु, परन्तु व्याख्यातारमपि शृणुमः। व्याख्याता अपि मूलं प्रति इङ्गितं करोति, वारिधि इति। वाह इति कुतः उक्तं मूले? वाह वारी इति पश्यामः। कथयति वारशब्दः रेफान्तः नपुंसकलिङ्गः। आपः स्त्री भूम्नि वारवारी इत्यमरः। वारशब्दात् स्वमोर्लुक् नाम स्वोर्नपुंसकात् इत्यनेन लुक् भवति। रेफस्य विसर्गः, एवं खलु, रेफस्य स्थाने विसर्गः इति भावः। आं, तर्हि प्रथमपुरुषस्य एकवचने तत्र किं रूपं? वाह इति भवति। नपुंसकलिङ्गे अस्ति इदं, पश्यन्तु। आम्, यत्तु वारि वारिणि वारिणि इति श्रूयते तत्र तु वारि इति इकारान्तः शब्दः इति स्मरन्तु। एषः वार्यर्थे नाम जलार्थे वार इति भिन्नः कश्चन शब्दः रेफान्तः नपुंसकलिङ्गः। सम्यक्। तस्य च प्रथमाविभक्तेः एकवचने वाह इति रूपं भवति इति भावः। सम्यक्। ततः द्विवचने तत्र किं रूपम् उक्तं? वारी। नाम तदेव वार औ नपुंसकाच्च एवं खलु, तेन औ स्थाने शी इति भावः, नाम शी इति आदेशः, तस्य इ अवशिष्यते, वारी। बहुवचने तत्र वारि नाम जश्चसोः शी इत्यनेन शी इति आदेशः भवति, वारि इति रूपं भवति। तत्र मूले उक्तं खलु, अझलन्तत्वां ननुं, नाम वार् इति रेफः झल् प्रत्याहारेणान्तर भवति, अतः प्रकृते नुं न भवति, अतः वारि इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः तत्र अग्रे सम्बोधने अत्र कथं नाम अन्यानि रूपाणि अपि सकृत् वदामः। व्याख्यात्रा तु अन्येषां रूपाणां तदेव सरलत्वात् परिगणनं न कृतं, न च मूले दृश्यते। अस्माभिः तु सकृत् तानि रूपाणि उच्चेरन्। अस्तु। सम्बोधने हे वाह, हे वारी, हे वारि तद्वदेव। द्वितीया अपि समाना एव, वाह वारी वारि। तृतीया वारा वार्भ्यां वार्भिः। चतुर्थी वारे वार्भ्यां वार्भ्यः। पञ्चमी वारः वार्भ्यां वार्भ्यः। षष्ठी वारः वारोः वारां। सप्तमी वारिवारोः वार्षु। एवं रीत्या रूपाणि अत्र ज्ञेयानि। सरलानि एव इति कृत्वा सर्वाणि नोक्तानि इति एकः रेफान्तः शब्दः। द्वितीयः तत्र कथयति व्याख्याता, मूले उक्तं चत्वारि, व्याख्याता तत्रैव इङ्गितं करोति चत्वारीति कथयति। चतुरशब्दः नित्यं बहुवचनान्तः कथयति। तस्य जश्चसोः शिः नाम तस्मात् जस् प्रत्ययः शस् प्रत्ययः च भवति, तयोः स्थाने शि इति आदेशः भवति, इ इति अवशिष्यते। चतुर इ कथयति। तस्य सर्वनामस्थानत्वात् नाम शि इत्यस्य सर्वनामस्थानत्वं भवति इति कृत्वा चतुरण्डुहोरामुदात्ताः इति प्रकृतेः आम्, एवं खलु। अतः चतु आ र यण भवति, चत्वार इ कथयति। स च मित्वात् अन्त्यात् अचः उकारात् परतः, एवं खलु। चत्वारः इत्यादिषु पुंसि पठितः खलु, तद्वदेव। उकारात् परः, उकारस्य यण, एवं खलु। चत्वार इ कथयति। अझलन्तत्वात् ननुम् इति भावः, नाम प्रकृते रेफः झल् प्रत्याहारे नान्तर्भवति, अतः नपुंसकस्य झलचः इत्यनेन नुमपि न भवति, अतः चत्वारि इति रूपं सिद्धं भवति। सम्यक्। तर्हि तत्र चत्वारि प्रथमायां, चत्वारि द्वितीयायां, चतुर्भिः इति तृतीयायां, तदनन्तरं चतुर्भ्यः चतुर्णां, ततश्च षट्चतुर्भ्यश्च इत्यनेन तत्र नुट् स्मर्तव्यः चतुर्णाम् इत्यत्र। सप्तमी बहुवचने च चतुर्षु इति रूपं च तत्र अवगन्तव्यं। सम्यक्।
कथयति व्याख्याता इति रेफान्ताः नाम एवञ्च अत्र रेफान्ताः अथवा रकारान्ताः शब्दाः अपि सम्पन्नाः इति भावः। सम्यक्। ततः कथयति अथ मकारान्ताः निरूप्यन्ते इति खलु। नाम हल्वर्णेषु इदानीम् अग्रिमः मकारः स्वीकृतः, तदन्ताः शब्दाः अधुना उच्यन्ते, तेषां निरूपणं क्रियते इति भावः। कथयति किं शब्दात् नाम किम् इति शब्दः सर्वादिगणे पठितः वर्तते, तं शब्दं स्वीकृत्य विमर्शमारब्धवान् अस्ति। किं शब्दात् स्वमोर्लुकि प्रत्ययलक्षणमाश्रित्य विभक्तिपरकत्वात् कादेशमाशङ्क्य आह नाम कादेशः अत्र स्यात् केन, किमः कः इत्यनेन। कथयति नलुमतेति मूले उक्तं खलु, नलुमताङ्गस्य इति कादेशो न नाम प्रकृते प्रत्ययलक्षणस्य निषेधः उच्यते, यतोहि लुकालुप्तः वर्तते। कः? सुप्रत्ययः। कथयति सोः अमश्च अन्यत्र कादेशे सर्वत्र सर्वशब्दवत् रूपाणि नाम अस्तु, नाम तर्हि सुप्रत्यये परतः सु इत्यस्य लोपः भवति, अम् इत्यस्यापि लोपः भवति, अतः तत्र कादेशो न भवति, अतः तत्र किम् इत्येव रूपं भवति। सम्यक्। किमः कः इति तु न भवति, यतोहि परतः सुप्रत्ययः एव न लभ्यते प्रत्ययलक्षणाभावात्, लुकालुप्तत्वात् नलुमताङ्गस्य इति प्रत्ययलक्षणनिषेधप्रवृत्त्या इति भावः। सम्यक्। तर्हि किम् इति रूपम् अग्रे कथयन्नस्ति, नाम तदेव सोः अमश्च अन्यत्र नाम सुप्रत्ययम् अम् इति प्रत्ययञ्च विहाय अन्यत्र सर्वशब्दवत् रूपाणि नाम सर्वशब्दस्य यथा रूपाणि भवन्ति तद्वदेव रूपाणि अत्रापि वर्तन्ते, नाम सर्वशब्दस्य नपुंसकलिङ्गे यथा रूपाणि तद्वदत्रापि इति भावः। सम्यक्। के कानि नाम के नाम तदेव कादेशः भवति, का औ तस्य स्थाने शी इति आदेशः नपुंसकाच्च, गुणः के इति भवति, बहुवचने कानि, क इति, ततश्च जस् तस्य इ इति शी इति आदेशः, ततः नपुंसकस्य झलचः इत्यनेन नुमागमः, एवं खलु उपधः वृद्धिः, कान् इ कानि इति रूपं सिद्धं भवति। एवञ्च किं के कानि तत्र द्वितीयायामपि किं के कानि इत्येव रूपं। सम्यक्। ततः यथा पुंसि रूपाणि साधितानि तद्वदेव केन काभ्यां कैः, कस्मै काभ्यां केभ्यः, कस्मात् काभ्यां केभ्यः, कस्य कयोः केषां, कस्मिन् कयोः केषु, एवं रीत्या अस्य शब्दस्यापि रूपाणि अत्र ज्ञातव्यानि। सम्यक्। अग्रे कथयति इदमिति मूले इदम् इत्युक्तं खलु। कथयति स्वमोर्लुकिरूपम् एवं खलु, न तत्र सुप्रत्ययपरतः अप्रत्ययपरतः च लुकि सति इदम् इत्येव रूपं तत्र लब्धं भवति इति भावः। कथयति इदमोमः दश्च इत्यादिविधयो न भवन्ति, नाम इदम् इत्यस्य मकारस्य मकारः दश्च नाम दत्वं मकारस्य दत्वञ्च एते विधयः न भवन्ति। कुतः? तदर्थं प्रत्ययः परतः अपेक्षितः भवति खलु। कथयति नलुमताङ्गस्य इति निषेधात् इति भावः इति, नाम तत्र प्रत्ययलक्षणत्वेन विभक्तिपरकत्वमेव न लभ्यते इति कारणात्। सम्यक्। अतः इदम् इति रूपं लब्धं भवति। तत्र इमे इति रूपविषये कथयति किं पश्यन्तु। औङि अत्वं नाम इदम् औ, ततः चिरादिनामः एवं खलु, इद औ कथयति पररूपम् इद औ, दश्च इति दस्य मः एवं खलु, इम औ नपुंसकाच्यति शी भावः, इम ई गुण इति भावः, नाम तदेव तत्र गुणः भवति आदुगुणः इत्यनेन, अतः इमे इति रूपं तत्र सिद्धं भवति। सम्यक्। इतः अग्रे यानि रूपाणि वर्तन्ते, ये च विशेषाः वर्तन्ते, तान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते।
मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।